श्रीनिवासाय मंगलो ध्यायामि ध्यानं समर्पयामि प्रणमा स्वागत प्रतिमा स्थापना अभिवदगणमुद्रा प्रदर्शया प्रदयाय नमः शिरसे स्वाहा शिखाय विष्णुदेवताय नेत्राभ्यामशक अस्त्राय फट किरीटा कुंडला वनमाला श्रीवत्सा कौस्तुभा चित्रा शंखा पद्मा गदा पादाग्रे गरुडमुद्राञ्च प्रदर्शयेत् श्री स्वामिने नमः स्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि त्रिमुखमण्डले त्रिवारं शुद्ध आचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि ओम सहना भवतो सहनो भुनक्तो सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्तिः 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 स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थमुपवीतार्थं पुष्पाणि समर्पयामि दिव्य श्रीचन्दनं धारयामि हरिद्रा कुङ्कुमादि परिमलद्रव्याणि समर्पयामि पुष्पैः पूजयामि केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वासुदेवाय नमः नानाविधपरिमलपत्रपुष्पाक्षरान् समर्पयामि सुपरिमलधूपमाघ्रापयामि दीपं दर्शयामि उद्दीप्य स्वजातवेद पघ्नन्निरर्जन्ममापशोकष्टमष्टमादः जीवनन्त दिशो दिशा अथा नैवेद्यं फलं प्रोक्ष्य परिशिक्ष्य ओम देवस्य त्वासरितः प्रसवे अश्विनोर्बाहुभ्यां पुष्पहस्ताभ्यामाददे मध्ये मध्ये पानीयं समर्पयामि उत्तरापोषणं समर्पयामि हस्ते प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि मंगलमः नीराजनं दद्यात् అయ్యొక్క జల నారాయణ స్వామి వారికి నక్షత్ర హారతిని పోతున్నారు అర్చక స్వాములు అందరూ కూడా గోవింద నామము చెబుతూ నుంచి నమస్కారం చేసుకోవాలి లక్ష్మీ श्रीनारायण स्वामिनः सुप्रीताः सुप्रसन्नाः वरदा भवन्तु।